ಓಂ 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 ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ. ಓಂ ಶ್ರೀ ಸರಸ್ವತ್ಯೈ ನಮಃ. ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಸಮಸ್ತ ಜನ ಕಲ್ಯಾಣೇ ನಿರತಂ ಕರುಣಾಮಯಂ ನಮಾಮಿ ಚಿನ್ಮಯಂ ದೇವಂ ಸದ್ಗುರುಂ ಬ್ರಹ್ಮವಿದ್ವರಂ ಸದ್ಗುರುಂ ಬ್ರಹ್ಮವಿದ್ವರಂ ಯೋ ಅಂತಃ ಪ್ರವಿಶ್ಯ ಮಮ ವಾಚಮಿಮಾಂ ಪ್ರಸುಪ್ತಾಂ सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्. प्राणान्नमो भगवते पुरुषाय तुभ्यम्. ॐ नमो भगवते वासुदेवाय. शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. ईश्वरः परमः कृष्णः सच्चिदानन्दविग्रहः अनादिरादिर्गोविन्दः सर्वकारणकारणं कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे पृथासुतं सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नुमः. रमापतिपदां भोज परिस्फुरति मानसं सेनापतिमहं वन्दे विश्वक्सेनं निरन्तरं प्रह्लाद नारद पराशर पुण्डरीक व्यासम्बरीश शुक शौनक भीष्मदाल्भ्यान् रुक्माङ्गदार्जुन वसिष्ठ विभीषणादीन् पुण्यानिमान् परमभागवतान् स्मरामि. ॐ नमो भगवते वासुदेवाय. जन्माद्यस्य यतोऽन्वयादितरतः चार्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदाय यथा विनिमयः यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि. धर्मः प्रोज्झितकैतवोऽत्र परमः निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्. श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते प्रकृतिभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरह कातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि. यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतितीर्थतान्तमोऽन्धम् संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां. नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्. कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः. नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये. यस्य भगवदाख्या सर्वेषां भक्तिदानृणां स एव करुणा सिन्धुः बोधितात्मा गुरुर्मम. तस्मै श्री वासुदेवाय धरणीसुररूपिणे गुरुवायुपुरेशाय तुभ्यं श्री गुरवे नमः. शङ्खचक्रगदा पद्मधारिणे गुरुरूपिणे गुरुवायुपुरेशाय
वासुदेवाय ते नमः। संसारसागरे मग्नं दीनं मां करुणानिधे। कर्मग्राहगृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि। स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे। मनोरथो मदीयोऽयं सफलः सर्वथा त्वया। निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव। शुकरूपप्रबोधज्ञ सर्वशास्त्रविशारद। एतत्कथा प्रकाशेन मदज्ञानं विनाशय। पीताम्बरं करविराजितचक्रशङ्खं कौमोदकी सरसिजं करुणासमुद्रं। राधासहायमतिसुन्दरमन्दहासं वातालयेशं मनिशं हृदि भावयामि। वातालयेशमनिशं हृदि भावयामि। Pranams to the Lord. Pranams to all Mahatmas in tonight's Srimad Bhagavat Mahapuran session. We are in Canto 2, going to start today with the 8th chapter. Let us begin without any delay. Rajama, let's have you first. Others can raise hands. Athashtamodhyayah. In this, King Parikshit asks various questions of the sage Shuka. Rajovacha. राजोवाच ब्रह्मणा चोदितो ब्रह्मन्। ब्रह्मणा चोदितो ब्रह्मन्. Instead of saying bha, say bra. Brahman, brahmana. ब्रह्मणा चोदितो ब्रह्मन्. Brahmana. ब्रह्मणा. No, not bra. Brahm. ब्रह्मणा. No, the bha is happening, right? Instead of bha, say only ba, alpa prana. Brahmana. ब्रह्मणा चोदितो So now ब्रह्मन्. brahmana has happened. Add one ha. Brahmana. ब्रह्मणा. So brah is happening. Ha don't say. Say ma first. Brahmana. ब्रह्मणा. Mana no. Hana. ब्रह्मणा. So we are saying brah. Ha is coming. Don't bring ha over there. Say brahm, ma first, and then ha. Hana. Brahmana. ब्रह्मणा. Ah. ब्रह्मणा. So brahmana. Then what is that? Brahman. First ma and then ha. Brahmana. Brahmana. Then it is chodito. Brahman. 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 Okay. Brahmana chodito Brahman. Correct. Gunakhyane gunasya cha. Gunakhyane gunasya cha. Yasmai yasmai yatha praha. Yasmai yasmai yatha praha. Narado devadarshanaha. Narado devadarshanaha. Etadveditumichhami. Etadveditumichhami. Tattvam veda vidam vara. Tattvavidam. Tattvam after that? Veda vidam vara. Tattvam veda vidam. Okay. Tattvam veda vidam vara. Hareradbhutaviryasya. Hareradbhutaviryasya. Kathalokasumangalaha. Kathalokasumangalaha. Kathayasva mahabhaga. Kathayasva mahabhaga. Yathaham akhilatmani.
यथाहमखिलात्मनि कृष्णे निवेश्य निस्सङ्गम् कृष्णे निवेश्य निस्सङ्गम् मनस्त्यक्ष्ये कलेवरम् मनस्तक्ष्ये कलेवरम् त्यक्ष्ये मनस्त्यक्ष्ये कलेवरम् शृण्वतः श्रद्धया नित्यम् शृण्वतः श्रद्धया नित्यम् नित्यम् गृणतश्च स्वचेष्टितम् गृणतश्च स्वचेष्टितम् कालेन नातिदीर्घेण कालेन नातिदीर्घेण भगवान् विशते हृदि भगवान् विशते हृदि प्रविष्टः शमयति कर्णरन्ध्रे प्रविष्टः कर्णरन्ध्रेण प्रविष्टः कर्णरन्ध्रेण स्वानां भावसरोरुहम् स्वानां भावसरोरुहम् धुनोति शमलं कृष्णः धुनोति शमलं कृष्णः सलिलस्य यथा शरत् सलिलस्य यथा शरत् धौतात्मा पुरुषः कृष्णपादमूलन्न मुञ्चति धौतात्मा पुरुषः कृष्णपादमूलन्न मुञ्चति मुक्त सर्वपरिक्लेशः मुक्तसर्वपरिक्लेशः पान्थस्वशरणं यथा आन्धस्वशरणं यथा Shall I repeat? Yes. ब्रह्मणा चोदितो ब्रह्मन् गुणाख्याने गुणस्य च यस्मै यस्मै यथा प्राह नारदो देवदर्शनः एतद्वेदितुमिच्छामि तत्त्वं तत्त्ववेदविदां वर हरेरद्भुतवीर्यस्य कथालोकसुमङ्गलाः कथयस्व महाभागा यथाहमखिलात्मनि कृष्णे निवेश्य निस्सङ्गम् मनस्त्यक्ष्ये कलेवरम् शृण्वतः श्रद्धया नित्यम् गृणतश्च स्वचेष्टितम् कालेन नातिदीर्घेण भगवान् विशते हृदि प्रविष्टः कर्णरन्ध्रेण स्वानां भावसरोरुहम् धुनोति शमलं कृष्णः सलिलस्य यथा शरत् धौतात्मा पुरुषः कृष्णपादं मूलन् धौतात्मा पुरुषः कृष्णपादमूलं न मुञ्चति मुक्तसर्वपरिक्लेशः पान्थस्वशरणं यथा. Excellent. Thank you, Rajamma. The king said, Narada is wont to reveal Narada is wont to reveal the form of the Lord to those who are ripe for his sight, O holy sage. Therefore, when Brahma urged him to describe at length the virtues of the Lord who transcends the three gunas, to what particular individuals did he discourse about those virtues and in what manner? I'm curious to know this in reality from you, who are foremost among the knowers of the Vedas, for the stories of Sri Hari, who possesses marvelous powers, are a source of the highest blessing to the world. Tell me, highly blessed sage, how am I to fix my mind, which is free from all attachment, on Krishna, the soul of the universe,
before casting off this body. Huh? It's coming back to our meditation, huh? The Lord enters before long the heart of the man who daily listens with reverence to his stories and also narrates his doings. Reaching the lotus of his devotees' heart through the cavity of their ears, Sri Krishna rids it of all impurities, even as autumn turns the water of rivers clear. He whose heart is thus purified is rid of all afflictions of mundane life and would never abandon the soles of his feet, just as a traveler who has returned home after a long and tedious journey would not leave his own roof. राजोवाच ब्रह्मणा चोदितो ब्रह्मन् गुणाख्याने गुणस्य च यस्मै यस्मै यथा प्राह नारदो देवदर्शनः एतद्वेदितुमिच्छामि तत्त्वं वेदविदां वर हरेरद्भुतवीर्यस्य कथालोकसुमङ्गलाः कथयस्व महाभाग यथाहमखिलात्मनि कृष्णे निवेश निस्सङ्गम् मनस्त्यक्ष्ये कलेवरम् शृण्वत श्रद्धया नित्यम् गृणतश्च स्वचेष्टितम् कालेन नातिदीर्घेण भगवान् विशते हृदि प्रविष्टः कर्णरन्ध्रेण स्वानां भावसरोरुहम् धुनोति शमलं कृष्णः सलिलस्य यथा शरत् धौतात्मा पुरुषः कृष्णपादमूलं न मुञ्चति मुक्त सर्वपरिक्लेशः पान्थस्वशरणं यथा। लताजी यदधातु मतो ब्रह्मन् यदधातु मतो ब्रह्मन् देहारम्भोऽस्य धातुभिः देहारम्भोऽस्य धातुभिः यदृच्छया हेतुना वा यदृच्छया हेतुना वा भवन्तो जानते यथा भवन्तो जानते यथा आसीद्यदुदरात् पद्मम् आसीद्यदुदरात् पद्मम् लोकसंस्थानलक्षणम् लोकसंस्थानलक्षणम्. Yeah, are you able to? Or you want to do one? No, I will just drink my hot. Yes. And you keep that lehyam closer to you. I had it just before the class. Thank you. आसीद्यदुदरात् पद्मम् लोकसंस्थानलक्षणम् यावानयं वै पुरुष यावानयं वै पुरुषः we should do. यावानयं वै पुरुषः यावानयं वै पुरुषः यत्तावयवैः पृथक् तावानसाविति प्रोक्तः संस्थावयववानिव अजसृजति भूतानि भूतात्मा यदनुग्रहात् तदृशे येन तद्रूपम् नाभिपद्मसमुद्भवः स चापि यत्र पुरुषः विश्वस्थित्युद्भवाप्ययः मुक्त्वात्ममायां मायेशः शेते सर्वगुहाशयः
शेते सर्वगुहाशयः पुरुषावयवैर्लोकाः पुरुषावयवैर्लोकाः सपालाः पूर्वकल्पिताः सपालाः पूर्वकल्पिताः लोकैरमुष्यावयवाः लोकैरमुष्यावयवाः सपालैरिति शुश्रुमा सपालैरिति शुश्रुमा यदधातुमतो ब्रह्मन् देहारम्भोऽस्य धातुभिः यदृच्छया हेतुना वा भवन्तो जानते यथा आसीद् यदुदरात् पद्मं लोकसंस्थानलक्षणं यावानयं वै पुरुषः इयत्तावयवैः पृथक् तावानसाविति प्रोक्तः तावानसाविति प्रोक्तः Oh, the tune. तावानसाविति प्रोक्तः संस्थावयवानिव अजसृजति भूतानि भूतात्मा यदनुग्रहात् ददृशे येन तद्रूपं नाभि पद्मः समुद्भवः स चापि यत्र पुरुषः विश्वस्थित्युद्भवाप्ययः ययः मुक्त्वात्ममायां मायेशः शेते सर्वगुहाशयः पुरुषावयवैर्लोकाः सपालाः पूर्वकल्पिताः लोकैरमुष्यावयवाः सपालैरिति शुश्रुमा. The soul, O divine sage, has no connection with the elements, yet it takes a body, which is made up of these very elements. You know, in reality, whether this happens as a matter of course or due to some causes, karma, etc. The Lord, from whose abdomen sprang up the lotus representing the 14 worlds, has been spoken of as distinctly endowed with the same limbs and the same number of limbs as an ordinary human being, the measurements alone being his own. Hence, he is just like a common man. In what way then does he differ from man? It is by his grace that Brahma, who represents all beings, creates them, and it is by his grace alone that he was able to behold his divine form, though born of the lotus sprung from his navel. Where does that supreme person, who is the Lord of Maya and the indweller of all hearts, and from whom proceed the creation, preservation, and destruction of the universe, rest after throwing off the wheel of his Maya? We have heard from yourself that the various worlds, together with their guardian deities, were formally conceived in the limbs of the Supreme Person, and then again they were conceived as his limbs. यदधातुमतो ब्रह्मन् देहारम्भोऽस्य धातुभिः यदृच्छया हेतुना वा भवन्तो जानते यथा आसीद् यदुदरात् पद्मं लोकसंस्थानलक्षणं यावानयं वै पुरुषः यत्तावयवैः पृथक् तावानसाविति प्रोक्तः संस्थावयववानिव अजसृजति भूतानि भूतात्मा यदनुग्रहात् ददृशे येन तद्रूपं नाभिपद्मसमुद्भवः स चापि यत्र पुरुषः विश्वस्थित्युद्भवाप्ययः मुक्त्वात्ममायां मायेशः शेते सर्वगुहाशयः पुरुषावयवैर्लोकाः सपालाः पूर्वकल्पिताः लोकैरमुष्यावयवाः सपालैरिति शुश्रुमा. Nikhila ji. Sri Hari ji would also chant, right? Yes. Yes.
So first 5 Nikhila ji and next 5 Sri Hari ji. Yavan kalpo vikalpo va यावान् कल्पो विकल्पो वा यथा कालोऽनुमीयते यथा कालोऽनुमीयते भूतभव्यभवच्छब्दः भूतभव्यभवच्छब्दः आयुर्मानं च यत्सतः आयुर्मानं च यत्सतः कालस्यानुगतिर्यातु कालस्यानुगतिर्यातु लक्ष्यतेऽन्वी बृहत्यपि लक्ष्यतेऽन्विबृहत्यपि यावत्यः कर्म गतयः यावत्यः कर्मगतयः यादृशीर्द्विजसत्तमा यादृशीर्द्विजसत्तमा यस्मिन् कर्म समावायः यस्मिन् कर्म समावायः वायः यथा येनोपगृह्यते यथा येनोपगृह्यते गुणानां गुणिनां चैव गुणानां गुणिनां चैव परिणाममभीप्सताम् परिणाममभीप्सताम् भूपातालककुव्योमग्रहनक्षत्रभूभृता भूपातालककुभ्यो कुभ्यो व्योम कुव्योमग्रहनक्षत्रभूभृताम् भूपातालककुभ्यो कुव्योमग्रहनक्षत्रभूभृताम् ककुब so भू पाताल ककुब व्योम ग्रह नक्षत्र भूभृता सरित्समुद्रद्वीपानां सरित्समुद्रद्वीपानां सम्भवश्चैतदोकसाम् सम्भवश्चैतदोकसाम् प्रमाणमण्डकोशस्य प्रमाणमण्डकोशस्य बाह्याभ्यन्तरभेदतः बाह्याभ्यन्तरभेदतः महताञ्चानुचरितम् महताञ्चानुचरितम् वर्णाश्रमविनिश्चयः वर्णाश्रमविनिश्चयः यावान् कल्पो विकल्पो वा यथा कालोऽनुमीयते भूतभव्यभवच्छब्दः आयुर्मानं च यत्सतः कालस्यानुगतिर्यातु लक्ष्येतेऽन्विबृहत्यपि या यावत्यः कर्मगतयः यादृशीर्द्विजसत्तमः यस्मिन् कर्म सप्तम not सप्तमः सप्तम यावत्यः कर्मगतयः यादृशीर्द्विजसत्तमा यस्मिन् कर्म समावायः यथा येनोपगृह्यते गुणानां गुणिनां चैव परिणाममभीप्सताम् भूपातालकबुद्ध्योग्मग्रहनक्षत्रभूभृतां सरित्समुद्रद्वीपानां सम्भवश्चैतदोकसां प्राणामण्डककेशस्य कोशस्य प्रमाणमण्डककेशस्य बाह्याभ्यन्तर कोशस्य not के को प्राणामण्डककोशस्य प्रमाण बाह्य प्रमाण प्रमाणमण्डकोशस्य बाह्याभ्यन्तरभेदतः महताञ्चानुचरितं वर्णाश्रमविनिश्चयः Sri Hari ji. Next 5 युगानि युगमानञ्च युगानि युगमानञ्च धर्मो यश्च युगे युगे धर्मो यश्च युगे युगे अवतारानुचरितम्
अवतारानुचरितम् यदाश्चर्यतमौ हरेः यदाश्चर्यतमो हरेः नृणां साधारणो धर्मः नृणां साधारणो धर्मः सविशेषश्च यादृशः सविशेषश्च यादृशः श्रेणीनां राजर्षीणां च श्रेणीनां राजर्षीणां च धर्मकृच्छ्रेषु जीवताम् धर्मः कृच्छ्रेषु जीवताम् तत्त्वानां परिसङ्ख्यानम् तत्त्वानां परिसङ्ख्यानाम् तत्त्वानां परिसङ्ख्यानम् लक्षणं हेतुलक्षणम् लक्षणं हेतुलक्षणम् पुरुषाराधनविधिः पुरुषाराधनविधिः योगस्याध्यात्मिकस्य च योगस्याध्यात्मिकस्य च योगेश्वरैश्वर्यगतिः योगेश्वरैश्वर्यगतिः लिङ्गभङ्गस्तु योगिनाम् लिङ्गभङ्गस्तु योगिनाम् वेदोपवेदधर्माणाम् वेदोपवेदधर्माणाम् इतिहासपुराणयोः इतिहासपुराणयोः सम्प्लवः सर्वभूतानां सम्प्लवः सर्वभूतानां विक्रमः प्रतिसङ्क्रमः विक्रमः प्रतिसङ्क्रमः इष्टापूर्तस्य काम्यानाम् इष्टापूर्तस्य काम्यानाम् त्रिवर्गस्य च यो विधिः त्रिवर्गस्य च यो विधिः विधिः शब्द युगानि युगमानञ्च धर्मो यश्च युगे युगे अवतारानुचरितम् यदाश्चर्यतमो हरेः नृणां साधारणो धर्मः सविशेषश्च यदृशः यादृशः सविशेषश्च यादृशः श्रेणीनां राजर्षीणां च धर्मः कृच्छ्रेषु जीवताम् तत्त्वानां परिसङ्ख्यानं लक्षणं हेतुलक्षणं पुरुषाराधनविधिः योगस्याध्यात्मिकस्य च योगेश्वरैश्वर्यगतिः लिङ्गभङ्गस्तु योगिनां वेदोपवेदधर्माणाम् इतिहासपुराणयोः सम्प्लवः सर्वभूतानां विक्रमः सम्प्लवः सर्वभूतानां विक्रमः प्रतिसङ्क्रमः इष्टापूर्तस्य काम्यानां त्रिवर्गस्य च यो विधिः. Thank you, Sri Hari Ji, Radha Krishnan Ji, for next 5 verses. यश्चानुशायिनां सर्गः यश्चानुशायिनां सर्गः पाखण्डस्य च सम्भवः पाखण्डस्य च सम्भवः आत्मनो बन्धमोक्षौ च आत्मनो बन्धमोक्षौ च व्यवस्थानौ स्वरूपतः व्यवस्थानौ स्वरूपतः यथात्मतन्त्रो भगवान् यथात्मतन्त्रो भगवान् विक्रीडत्यात्ममायया विक्रीडत्यात्ममायया विसृज्य वा यथा मायाम् विसृज्य वा यथा मायाम्
Hmm. Udaste would be the word. Udaste Udaste. would be the word. Udaste Sakshivat Vibhu. Udaste would be the word. Hmm. In Kannada, it is written Udasina, like, ignoring. Maybe that is Udaste, ignoring. Okay, then that is fine. Then that would be the word. Visvija yatha udaste sakshivat vibhuः Udaste sakshivat vibhuः sarvametaccha bhagavan sarvamedaccha bhagavan pruchhate menu purvashah pruchhate menu purvashah तत्त्वतोऽर्ह्यस्युदाहर्तुम् तत्त्वदोर्ह्यस्युदाहर्तुम् प्रपन्नाय महामुने प्रपन्नाय महामुने अत्र प्रमाणौ हि भवान् अत्र प्रमाणं हि भवान् परमेष्ठी यथात्मभूः परमेष्ठी यथात्मभूः परे चेहानुतिष्ठन्ति परे चेहानुतिष्ठन्ति पूर्वेषां पूर्वजः कृतम् पूर्वेषां पूर्वजैः कृतं न मे सवः परायन्ति न मे सवः परायन्ति ब्रह्मन्नशनादमि ब्रह्मन्ननशनादमि पिबतोच्युत पीयूषम् पिबदोच्युतपीयूषम् अन्यत्र कुपिता द्विजात् अन्यत्र कुपिताद्विजात् these five. Yeah. I'm trying to search that udaste thing in one hand. So by the time you finish reading, I probably would get it. यश्चानुशायिनां सर्गः आखण्डस्य च सम्भवः आत्मनो बन्धमोक्षौ च व्यवस्थानं स्वरूपतः यदात्मतन्त्रो भगवान् विक्रीडत्यात्ममायया विसृज्य वा यथा मायाम् उदास्ते साक्षिवद्विभुः सर्वमेतच्च भगवान् पृच्छदे मेनुपूर्वशः सत्त्वदोहस्युदाहर्तुम् प्रपन्नाय महामुनि अत्र प्रमाणं हि भगवान् परमेष्ठी यदात्मभूः परे चेहानुतिष्ठन्ति पूर्वेषां पूर्वजैः कृतं न मे सवपरायन्ति ब्रह्मान्ननशनादमि पिबदोच्युतपीयूषम् अन्यत्र कुपिताद्विजात्. Thank you. That is insane. So udaste is ut aste. Ut halanta aste. Ut aste sakshivat vibhu. Ut indeed aste. Ut aste stands like witness, sakshivat, like witness, vibhu, all pervading. Indeed stands witness like all pervading. That is the meaning of the place. Ut aste, udaste. Otherwise it would have sat and bothered. What is the length of a Mahakalpa and smaller kalpas, vikalpas? How is the passage of time, which is referred to by the words
past, future, and present to be known. And what is the allotted span of life of creatures that have identified themselves with their physical body? Again, how can the subtle and long movements of time be perceived? And how many destinies are there to be reached through karma? And what is their character, O noblest sage? What questions, no? My God, we don't even get these kind of questions. Of the jivas who seek the fruit of the three gunas in the shape of birth in the higher or lower species of life, what type of jivas resort to what kind of action, in what manner, and for what kind of fruit intent? How do the earth and patala, the four quarters, that is that kakub, and the sky, that is the vyoma, graha, planets, nakshatra, stars, where you had stuck, I think Nikhilaji read that. The mountains and the rivers, seas and islands and creatures inhabiting these come into existence. What are the dimensions of the egg-shaped universe within and without? Pray tell me also the stories of exalted souls and the distinctive character of the different varnas, grades of society, ashramas, stages of life. Kindly also let me know the characteristics of various yugas, the duration of each, and the course of duties prescribed for each, on the one hand, and the most wonderful stories of Sri Hari's descent in the world of matter on the other. What are the common duties enjoined on men in general, and what are the special duties? Again, what are the duties peculiar to men following the different traits? Further, let me know the duties of royal sages as well as of men living in adverse circumstances. Kindly also tell me the number of various categories, ultimate principles, their distinctive character, as also the characteristic causality in respect of certain other categories, the method of worshipping the Supreme Person, as well as of the yoga taught by the sage Patanjali, what is known as Ashtanga Yoga or Yoga with 8 limbs. Again, what are the powers acquired by masters of yoga and what is their destiny? And how does the Linga Sharira, subtle body of the yogis, dissolve? Again, what is the distinctive character and the theme of the Vedas and the subsidiary Vedas, such as Ayurveda or the science of medicine, as well as of the Dharma Shastra, the books on law, the Itihasas, the epics and Puranas? How do the creation, preservation, and dissolution of beings take place? And what is the process of performing Vedic rites and works recommended by Smriti texts, such as digging of big and small wells and tanks, construction of temples to gods and gardens, etc., and bestowing food, as well as acts which are prompted by some selfish desire? Again, what is the unobjectionable method of pursuing the three objects of human aspiration? That is artha, worldly possession, dharma, the religious merit, and kama of sensuous enjoyment. How are the jivas whose individuality has been merged in Prakriti during the Mahapralaya, dissolution of the universe, that takes place at the end of Brahma's life, invested with the body again? And how does a heretical doctrine make its appearance? What is meant by bondage and emancipation of a soul? And again, what is meant by soul realizing its true character? I don't know if you are there in Shastra with Ahar group. Today this point came over there. The bondage and this and Arogya. So it came in terms of Sharira Vidya, but I've posted in that Shastra with group. Shastra with Ahara. How does the Lord, who is absolutely independent and all-pervading, sport his own Maya? And how, after throwing off the wheel of his Maya, does he stand unconcerned as a witness? Oh, so that udaste, how does he stand? Udaste.
How does he stand that witness? O great and divine sage, pray tell me all this in reality, one after another, since I have approached you with above questions and have sought refuge in you. You are an authority on these subjects, just like the self-born Brahma, the highest God. Others, however, blindly follow only what has been done by the ancestors of those who had gone before them. Rest assured, O divine sage, that this life of mine is not going to depart, but for the cause of the enraged Brahmana, even though I am abstaining from all food, drinking as I am the nectar dripping from your mouth in the form of the stories of Lord Achyuta. Wow, the entire chapter is only profound questions. यावान्कल्पो विकल्पो वा यथा कालोऽनुमीयते भूतभव्यभवच्छब्दः आयुर्मानञ्च यत्सतः कालस्यानुगतिर्यातु लक्ष्यतेऽन्वी बृहत्यपि यावत्यः कर्मगतयः यादृशीर्द्विजसत्तम यस्मिन् कर्म समावायः यथा नेनोपगृह्यते गुणानां गुणिनां चैव परिणाममभीप्सता भूपातालककुप्योमग्रह नक्षत्र भूभृतां सरित्समुद्रद्वीपानां सम्भवश्चैददोकसां प्रमाणमण्डकोशस्य बाह्याभ्यन्तरभेदतः महतां चानुचरितं वर्णाश्रमविनिश्चयः युगानि युगमानञ्च धर्मो यश्च युगे युगे अवतारानुचरितं यदाश्चर्यतमो हरेः नृणां साधारणो धर्मः सविशेषश्च यादृशः श्रेणीनां राजर्षीणां च धर्मकृच्छ्रेषु जीवितां तत्त्वानां परिसङ्ख्यानं लक्षणो हेतुलक्षणं पुरुषाराधनविधिः योगस्याध्यात्मिकस्य च योगेश्वरैश्वर्यगतिः लिङ्गभङ्गस्तु योगिनां वेदोपवेदधर्माणाम् इतिहासपुराणयोः सम्प्लवः सर्वभूतानां विक्रमः प्रतिसङ्क्रमः दृष्टापूर्तस्य काम्यानां त्रिवर्गस्य च यो विधिः यश्चानुशायिनां सर्गः पाखण्डस्य च सम्भवः आत्मनो बन्धमोक्षौ च व्यवस्थानं स्वरूपतः यथात्मतन्त्रो भगवान् विक्रीडत्यात्ममायया विसृज्य वा यथा मायाम् उदास्ते साक्षिवद्विभुः सर्वमेतच्च भगवन् पृच्छते मेनु पूर्वशः तत्त्वतोऽर्हस्युदाहर्तुम् प्रपन्नाय महामुने अत्र प्रमाणं हि भवान् परमेष्ठी यथात्मभूः परे चेहानुतिष्ठन्ति पूर्वेषां पूर्वजैः कृतं न मे सवः परायन्ति ब्रह्मन्नश्नननादमि पिबतोऽच्युत पीयूषम् अन्यत्र कुपिताद्विजात्. Wow, what a chapter this is. Loved it. Sachiv ji, this chapter's 3 verses and then next chapter also. We'll begin with you. Suta uvacha. Suta uvacha. Saupamantrito ratnya. Saupamantrito ratnya. Kathayamiti satpatehe. Kathayamiti satpatehe. Brahmarato bhrusham pritaha. Brahmarato bhrusham pritaha. Vishnuratena sansadi. Vishnuratena sansadi. Praha bhagavatan nama. Praha bhagavatan nama. Puranam brahma sammitam. Puranam brahma sammitam. Brahmane bhagavat proktam. Brahmane bhagavat proktam. Brahmakalpa upagate. Brahmakalpa upagate. Yadyat parikshidrishabha. Yadyat parikshid vrishabha. Pandunamanu pritchati. Pandunamanu pritchati. Anupurvyena tatsarvam. Anupurvyena yattat sarvam. Akhyatumupachakrame.
आख्यातुमुपचक्रमे। ॐ तत्सत् इति श्रीमद्भागवते महापुराणे ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पारमहंस्यां संहितायां द्वितीयस्कन्धे प्रश्नविधिर्नामाष्टमोऽध्यायः हरि ओम् तत्सत् प्रश्नविधिर्नामाष्टमोऽध्यायः हरि ओम् तत्सत्। सूत उवाच स उपामन्त्रितो राज्ञा कथायामिति उपामन्त्रितो राज्ञा कथायामिति स उपामन्त्रितो राज्ञा कथायामिति सत्पतेः ब्रह्मरातो भृशं प्रीतः विष्णुरातेन संसदि प्राह भागवतन्नाम पुराणं ब्रह्मसंहितं ब्रह्मणे भगवत्प्रोक्तं ब्रह्मकल्प उपागते यद्यत् परीक्षिद्वृषभः पाण्डुनामनुपृच्छति पूर्व्येण तत्सर्वम् आख्यातुमुपचक्रमे। ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे प्रश्नविधिर्नामाष्टमोऽध्यायः हरि ओम् तत्सत्। Suta continued, thus invited by King Parikshit, who had been rescued in his mother's womb by Lord Vishnu, that is Vishnu Rata, that word which we saw in the verse, himself to narrate the stories of the noble Lord in the midst of that assembly of sages. The sage Shuka was highly pleased. He expounded the same Bhagavad Purana, which had been taught by the Lord himself to Brahma the creator at the beginning of Brahma Kalpa, the very first kalpa of the present round creation, and which is held in the same esteem as the Vedas. He proceeded to answer seriatim of all the questions that had been asked by Parikshit, the foremost of the scions of Pandu. Thus ends the 8th discourse entitled The Statement of Questions in Book 2 of the great and glorious Bhagavad Purana, otherwise known as Paramahamsa Samhita. Suta uvacha saupamantrito राज्ञा कथायामिति सत्पतेः ब्रह्मरातो भृशं प्रीतः विष्णुरातेन संसदि प्राह भागवतन्नाम पुराणं ब्रह्मसंहितं ब्रह्मणे भगवत् प्रोक्तं ब्रह्मकल्प उपागते यद्यत् परीक्षिदृषभः पाण्डूनामनुपृच्छति आनुपूर्वेण तत्सर्वम् आख्यातुमुपचक्रमे। ॐ तत्सत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे प्रश्नविधिर्नामाष्टमोऽध्यायः हरि ओम् तत्सत्। श्रीकृष्णार्पणमस्तु. Let's enter into 9th with his krupa. So in the 9th chapter, Brahma beholds the divine abode of the Lord and is taught by him the text of Bhagavata consisting of 4 couplets only. Shri Shuka Uvacha. श्रीशुक उवाच Atmamaya Rajan आत्ममायामृते राजन् Parasyanubhavatmanaha परस्यानुभवात्मनः न घटेतार्थसम्बन्धः न घटेतार्थसम्बन्धः स्वप्नद्रष्टुरिवाञ्जसा स्वप्नद्रष्टुरिवाञ्जसा बहुरूप इवा भाति बहुरूप इवा भाति मायया बहुरूपया मायया बहुरूपया रममाणो गुणेष्वस्याः रममाणो गुणेष्वस्याः ममाहमिति मन्यते ममाहमिति मन्यते यर्हि वावमहिम्निस्वे यर्हि वावमहिम्निस्वे परस्मिन् कालमाययोः परस्मिन् कालमाययोः रमेतगतसम्मोहः रमेतगतसम्मोहः।
त्यक्त्वोदास्ते तदो भयम् त्यक्त्वोदास्ते तदो भयम् आत्मतत्त्वविशुद्ध्यर्थम् आत्मतत्त्वविशुद्ध्यर्थम् विशुद्ध्यर्थम् थमः प्रण विशुद्ध्यर्थम् यदाह भगवान् ऋतम् यदाह भगवान् ऋतम् ब्रह्मणे दर्शयन् रूपम् ब्रह्मणे दर्शयन् रूपम् रूपमव्यलीक ब्रह्मणे दर्शयन् रूपम् अव्यलीकव्रतादृतः अव्यलीकव्रताधृतः श्रीशुक उवाच आत्ममायामृते राजन् परस्यानुभवात्मनः न घटेतार्थसम्बन्धः स्वप्नदृष्टिरुवाञ्जसा बहुरूप इवा भाति मायया बहुरूपया रममाणो गुणेष्वस्याः ममाहमिति मन्यते यर्हि वावमहीम्नि स्वे परस्मिन् कालमाययोः रमेत गतसम्मोहः तस्य त्यक्त्वोदास्ते तदो भयम् आत्मतत्त्वविशुद्ध्यर्थम् यदाह भगवान् ऋतम् ब्रह्मणे दर्शयन् रूपम् अव्यलीकव्रताधृतः. Sri Suka said, even as a man can have no connection whatsoever with the object seen by him in a dream, so can the soul that transcends all material sheaths and is conscious itself have no connection in reality with the phenomena of this world, O king, except through the Lord's Maya deluding potency. It is on account of this multi-formed Maya that the spirit too appears as endowed with diverse forms. And when he begins to take delight in the material objects of sense, he develops the feeling of I and mine with reference to the body and all that pertains to it. Rid of all delusion, however, when he begins to revel in the glory of his own self, which is beyond the realm of time and beyond Maya, the Lord's deluding potency, he discards both these notions of I and mine and transcends the three gunas. I now proceed to expound the truth which the Lord was pleased to teach Brahma in order to enlighten him to the essential character of the spirit while revealing to him his own divine form in approbation of his true penance. What a start to the chapter, right? Beautiful verses. Shri Shuka Vacha Atmamayamrite Rajan Parasyanubhavatmanaha Naghatetartha Sambandhaha Swapnadrashturivanjasa Bahurupaiva Bhati Mayaya Bahurupaya Ramamano Guneshwasyaha Mamahamiti Manyate Yarhi Vavamahimnisve Parasmin Kalamayayoho Rameta Gata Sammohaha त्यक्त्वोदास्ते तदो भयम् आत्मतत्त्वविशुद्ध्यर्थम् यदाह भगवान् ऋतम् ब्रह्मणे दर्शयन् रूपम् अव्यलीकव्रताधृतः. Quickly we will finish the 4 verses and then pause. सादिदेवो जगतां परो गुरुः सादिदेवो जगतां परो गुरुः स्वधिष्ण्यमास्थायसि सृक्षयैक्षत स्वधिष्ण्यमास्थायसि सृक्षयैक्षत तानाध्यगच्छदृशमत्र सम्मताम् प्रपञ्चनिर्माणविधिर्यया भवेत् सचिन्तयन्त्वक्षरमेकदाम्भस्यु एकदाम्भस्य सचिन्तयन्त्वक्षरमेकदाम्भस्युपाशृणोद्दीर्घदितं वचो विभुः सचिन्तयन् द्व्यक्षर 2 अक्षराः
सचिन्तयन् द्व्यक्षरमेकदां वचो विभुः So, सचिन्तयन् द्व्यक्षरमेकदाम्भसि उपाशृणोत् सचिन्तयन् द्व्यक्षरमेकदाम्भसि उपाशृणोद्विर्गदितं वचो विभुः स्पर्शेषु यच्छोडशमेकविंश स्पर्शेषु यच्छोडशमेकविंशम् निष्किञ्चनानानृपयद्धनं विदुः निष्किञ्चनानानृपयद्धनं विदुः निशम्य तद्वक्तृदिदृक्षया दिशः निशम्य तद्वक्त्रदिदृक्षया दिशः विलोक्य तन्त्रान्यदपपश्यमानः विलोक्य तत्रान्यदपपश्यमानः स्वधिष्ण्यमास्थाय विमृश्य तद्धितम् स्वधिष्णमास्थाय विमृश्य तद्धितम् तपस्युपादिष्टैवादधे मनः तपस्युपादिष्ट इव दधे मनः दिव्यं सहस्राब्दममोघदर्शनः दिव्यं सहस्राब्दममोघदर्शनः जितानिलात्मा विजितो भयेन्द्रियः जितानिलात्मा विजितो भयेन्द्रियः तप्यतस्माखिललोकतापनम् अतप्यत्स्माखिल अतप्यत अतप्यत Here you again. I think I paused. So it is atapyata. You have to say full. Yeah. Atapyat. Okay. Atapyat sakhilalokatāpanam. तपस्तपीयां स्तपतां समाहितः तपस्तपीयां स्तपतां समाहितः स आदिदेवो जगतां परो गुरुः स्वधिष्ण्यमास्थाय सिसृक्षयैक्षत तान्नाध्यगच्छदृशमत्र सम्मतां प्रपञ्चनिर्माणविधिर्यया भवेत् सचिन्तयन् द्व्यक्षरमेकदाम्भस्युः उपाश्रणोद्विर्गदितं वचो विभुः स्पर्शेषु यच्छोडशमेकविंशं निष्किञ्चनानानृपयद्धनं विदुः निशम्य तद्वक्तदिदृक्षया दिशः विलोक्य तत्रान्य विलोक्य तत्रान्यदप निशम्य तद् वक्तृ निशम्य तद्वक्तृदिदृक्षया दिशः विलोक्य तत्रान्यदपपश्यमानः स्वधिष्ण्यमास्थाय विमृश्य तद्धितं तपस्युपादिष्ट इव दधे मनः दिव्यं सहस्राब्दममोघदर्शनः जितानिलात्मा विजितो भयेन्द्रियः अतप्यतस्माखिललोकतापनं तपस्तपीयां स्तपतां समाहितः. Thank you, Sajiv ji. That towards the end, that tune was different. It's okay. Sitting in his own abode, the lotus from which he had emanated, the deity, the supreme preceptor of all the three worlds, began to meditate with intent to proceed with the work of creation. He failed to obtain the vision which is regarded as valuable for this purpose, and with the help of which the creation of the phenomenal world would be taken in hand. While he was yet absorbed in thought, Brahma, the deity presiding over the entire creation, once heard near him the causal waters a word of 2 syllables, that is, the 16th and the 21st letter
sounds amongst the 25 hard consonants, that is ta and pa, that tapa. That is practice penance, uttered twice. That is tapa, tapa, he heard. It is this penance, O Parikshit, which is known to be the wealth of men of renunciation. On hearing this word, Brahma looked about in all directions, eager to behold the speaker. But failing to perceive any other being, he resumed his seat on the lotus once more, and taking it to be the sound advice, let his heart on penance, as if he enjoyed by the Lord. That foremost ascetic of all those given to austere penance, endowed as he was with unfailing vision, controlled his breath and mind, subdued his senses of perception as well as his organs of action, and with a composed mind practiced for a period 1,000 celestial years or 360,000 human years penance, which illumined all the worlds, that is revealed to him a plan of entire universe. So Brahman was not able to create universe. Lord prompted him by word tapa tapa. He heard only tapa tapa word. From that he took the cue and he sat for penance. And then he got the vision of how to make the world. Again, it is prompting of the Lord. Sadidevo jagatam paro guruhu swadhishnyamasthayasi srukshayaikshat tanya तान्नाध्यगच्छदृशमत्र सम्मतां प्रपञ्चनिर्माणविधिर्यया भवेत् सचिन्तयन्द्व्यक्षरमेकदाम्भसि उपाश्नोद्विर्गदितं वचो विभुः स्पर्शेषु यक्षोडशमेकविंशं निष्किञ्चनानां नृपयद्धनं विदुः निशम्य तद्वक्तृदिदृक्षया दिशः विलोक्य तत्रान्यदपपश्यमानः स्वधिष्ण्यमास्थाय विमृश्य तद्धितं तपस्युपादिष्टैवादधे मनः दिव्यं सहस्राब्दममोघदर्शनः जितानिलात्माभिजितो भयेन्द्रियः प्रतप्य तस्माखिललोकतापनं तपस्तपीयां स्तपतां समाहितः ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ श्रीकृष्णार्पणमस्तु सदा सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द नारायण Akhila Guru Bhagavan Namaste. With his immense kripa, we have embarked on the 9th chapter, completing the 8th chapter. It's going to be very, very beautiful. So stay alert. Chapter is very beautiful. And we'll continue next week. Sorry, I'm rushing because 3 minutes late for daily Gita in Singapore. It will be already 10:20 by then. So we'll, if any doubts, please WhatsApp me and start preparing your portions. Hari Om. Hari Om. Thank you, everyone. Thank you. Hari Om. Thank you. Thank you, Varshaji. Thank you. Hari Om, Varshaji. Thank you. Yeah, thank Hari Om. you. Thank you. Thank you. చెన్నై వాళ్ళ మాట్లాడుతుంటే